अनन्तगुणरूपाय विश्वरूपधराय च नमो माहात्मदेवेश अनन्ताय नमो नमः श्री अनन्तपद्मनाभस्वामी अष्टोत्तरशतनामावळि ॐ अनन्तपद्मनाभाय नमः ॐ अकारवाच्याय नमः ॐ मानसगोचराय नमः ॐ अनन्तलीलाय नमः ॐ अनन्तश्रीयै नमः ॐ अनन्तकीर्तये नमः ॐ अनन्तमहात्माय नमः ॐ अनन्तविद्याप्रभवे नमः ॐ अनन्त नमः ॐ अनन्तगुणगम्भीराय नमः ॐ अनन्तफलप्रदाय नमः ॐ अद्भुतविग्रहाय नमः ॐ अद्भुतबलाय नमः ॐ आदित्यकर्त्रय नमः ॐ आदित्येशाय नमः ॐ आध्यात्मविद्याय नमः ॐ आधारनिलयाय नमः ॐ अधिकप्रदाय नमः ॐ अदृष्टाय नमः ॐ अथर्वशत्रवे नमः ॐ अभूताय नमः ॐ अचिन्त्याय नमः ॐ अचलाय नमः ॐ अच्युताय नमः ॐ अतीन्द्रियाय नमः ॐ ॐ अमिताय नमः ॐ अक्षयाय नमः ॐ अक्षराय नमः ॐ अनीशाय नमः ॐ अव्ययाय नमः ॐ अर्घाय नमः ॐ आत्मतत्त्वाधिकाय नमः ॐ आदिविद्येशाय नमः ॐ अपरोत्तमाय नमः ॐ अर्जुनाय नमः ॐ अक्रूरोद्भवमुख्याय नमः ॐ अस्त्रभृतय नमः ॐ अनिरुद्धाय नमः ॐ अश्वत्थाय नमः ॐ अशेषवृक्षराजाय नमः ॐ अजाय नमः ॐ अनादिब्रह्मचारिणे नमः ॐ अनुल्लङ्घ्याय नमः ॐ आनन्दाय नमः ॐ अन्तर्व्यापिने नमः ॐ अनन्तसाक्षिणे नमः ॐ अनु उत्तमाय नमः ॐ असुरान्तकाय नमः ॐ अनिर्देश्यवपुषे नमः ॐ आदिदेवाय नमः ॐ अखिललोकेशाय नमः ॐ अनन्तमन्त्रकोटेशाय नमः ॐ आदिविदुषे नमः ॐ अखण्डीतधिये नमः ॐ आदिकूर्माय नमः ॐ अखिलाधाराय नमः ॐ अमरीकृतदेहाय नमः ॐ आत्मदाय नमः ॐ अखिलेष्टदाय नमः ॐ अनघाय नमः ॐ अद्वितीयतपोमूर्तये नमः ॐ आदिराजाय नमः ॐ अखिलार्तिहृते नमः ॐ अतीन्द्रियाय नमः ॐ अगस्त्यादिवन्दिताय नमः ॐ अखिलपुण्यकृते नमः ॐ अव्यक्ताय नमः ॐ अपराजिताय नमः ॐ अक्षरकृते नमः ॐ अघोराय नमः ॐ अरिमर्दनाय नमः ॐ अनिष्टमथनाय नमः ॐ असाध्यैकजगच्छास्त्रे नमः ॐ अप्रमेयाय नमः ॐ अमरप्रभवे नमः ॐ आत्मगुह्याय नमः ॐ आत्मवते नमः प्रमेयात्मने नमः ॐ असम्मिताय नमः ॐ अमोघाय नमः ॐ अमृताय नमः ॐ अनिमिषाय नमः ॐ अग्रगण्याय नमः ॐ अवर्तनाय नमः ॐ अहसंवर्तकाय नमः ॐ अनिलाय नमः ॐ असङ्ख्येयाय नमः ॐ अमृतांशूद्भवाय नमः ॐ अनलाय नमः ॐ अपान्निदये नमः ॐ अधिष्ठानाय नमः ॐ अशोकाय नमः ॐ अनन्ताय नमः ॐ श्रीमदनन्तपद्मनाभस्वामिने नमः इति श्री अनन्तपद्मनाभस्वाम्यष्टोत्तरशतनामावळी श्री अनन्तपद्मनाभमङ्गलस्तोत्रम् श्रियःकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीशेषशायिने अनन्तपद्मनाभाय मङ्गलम् स्यानन्दूरपुरीभाग्यभव्यरूपाय विष्णवे आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे हरिलक्ष्मीसमेताय पद्मनाभाय मङ्गलम् श्रीवैकुण्ठविरक्ताय शङ्खतीर्थाम्बुदे तटे रमया रममाणाय पद्मनाभाय मङ्गलम् अशेषचिदचिद्वस्तुशेषिणे शेषशायिने अशेषदायिने अनन्तपद्मनाभाय मङ्गलम् यत्पदम् परमम् सेव्यम् सदा पश्यन्ति सूरयः सेनापतिमुखास्तस्मै पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुख्यै पुत्रपौत्रादिशालिने समस्तपरिवाराय पद्मनाभाय मङ्गलम् योगिहृत्पद्मभानवे परस्मै ब्रह्मणे अनन्तपद्मनाभाय मङ्गलम् पराङ्कुशप्रबन्धोक्ति प्रथिताय परमात्मने पूर्णाय महते अनन्तपद्मनाभाय मङ्गलम् वञ्चिभूपशिरोरत्नरश्मिनीराजिताङ्घ्रये वाञ्छिताखिलदायास्तु पद्मनाभाय मङ्गलम् सर्वावयवसौन्दर्यसौवर्णशुषमाजुषे सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् योगेश्वराय कृष्णाय नरसिंहाय योगिने योगमुद्राभिरामाय पद्मनाभाय मङ्गलम् अनन्तपुरनाथाय निरन्तरदयामुचे अनन्तपद्मनाभाय नित्यश्रीनित्यमङ्गलम् इति श्री, श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्